वरुणस्य वरुणस्याग्निः आप्राद्या वा पृथिवी अन्तरिक्षको सूर्य आत्मा जगतस्तस्तु गजायान कीटा विविधते सुतते विश्वानरः सविता देव एदो अभियता जुवानो मत्सदानो विश्वं जगद विविद्वे मनीतौ जगदकच वृत्रहन्नुदगाय विसूर्जा सर्वं तदेन्द्रदेवशे कारण विश्वधरे सतो ज्योतिक्रतसि सूर्जा विश्वमाभासिरौचनं वातसूर्यस्य देवद्वन् तान्वहि त्वं मध्यागतर्विततगौ चञ्चभाराजदेतयुक्तः हरितः सहस्रादाद्राद्रीवा सतनुते श्रीमद्वैतन्मित्रस्य वरुणस्याभिचक्षे सूर्योरोपं गृह्णते द्यौरोपस्थे अनन्तमन्यदुषमस्य वाजः गृह्यवन्यहरितः सम्भरं देवन्महां वसि सूर्यवणादित्यमहां असीमहस्ते सदा महिमा वनसदैत्तादिवमहां असीमसूर्यस्रवसां महां वशीचन्द्रादिवमहां असीमन्नादेवाभ्यामसुतः पुरोहितो विभुज्योतिरदाभ्यं वासायन्त इव सूर्यं विश्वेदिन्द्रमक्षदा वसूनिजाते धनवान ओजसा प्रतिभागन्नदेधिमा अधिया देवा उदिता सूर्यस्य निरगोहसः विपृता निरवध्याद तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उदद्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं प्रत्यञ्च हिरण्येन सविता रथेन देवो जाति भुवनानि पश्यन्ना हरिः ॐ वा बोलो शिवाकाशी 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 काशी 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 शिवा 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 राहि मा पार्वतीनाथ पार्वतीनाथ सर्वदुःख सर्वपाप सर्वरोग सर्वकष्ट सर्वपीडा हरो भव हरि अम्ब नमस्ते रुद्रमन्यवौदोदैघवे नमः बाहुव्यामुदवे नमः जातेर्दृशेवातनौरगौरा पावकाशिने दयानस्तन्वा सन्तमया गिरिशन्ताभिजाकषेः जामेघं गिरिशन्तहस्ते विवर्गदवेशे वाङ्गिरिद्रदाङ्गुरवाहे गंसेः परुगं जगदासे वैनवचषात्वा गिरिशाच्च वदामशे जदानः सर्वमि जगदयक्ष्मगं सोमनाय सदा अद्यवौचदधिभक्ता प्रथमो दैव्यो विकगा अहिं च सर्वाजं भयं सर्वा च जातु धान्यो धराचिः परासुवायसौ दस्ताम्रौ वरुणौ तपबृहोषमङ्गलः जय जय नगो रुद्राय विदौ निषुषिताः सहस्रजौ वैघागुहेण एमहे यशौ जौ वज्रपतिनीलग्रीवौ विलोहितः उदैनङ्गोपाय दृशन्नदः षडौ घृणयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय वेणगयतौ जयशतवानो अन्तेभ्यो गरन्नवः प्रमञ्जधन्वरतो भयो रात्र्योऽम्बजासदैयतैकवः पराता भगवौ अपाविजन्तनौ गमतिनौ विशल्यौ बाणवामुदायनी संयकजा विगव आभुषनिकङ्गदेः जातेः तिर्मीष्टमहते बभूवदेदनो तयास्मान् विश्वतत्वमयक्ष्मया परिभुजा परिवेधनवराहीतिरस्तान् वृणक्तु विश्वदः यतौ जयघोदस्तवारे अथमन्निधिदम्बा भवतत्यलन्त्वगं सहस्राक्षसते गोधि निषेधसल्यानामगादिवानः समना भवानमत आयुधायानादताय विष्णवे उभाभ्यामुदतेन बाहुभ्यां तव धन्वने बाणौ महान्तमुदमानो अर्भगम्बान उक्षन्तमुदमान उक्षितम्बामानो भधीवितरं मोदमातरं मानः प्रियाधनवानरीरिकः मानस्तोके तनये मानरायुगे मानौ गौगमानौ वस्मे गोरीरिकः मानौ वीरानन्दमामिनो भदेरियमिवन्तः जगद्वाहवामहि नमो हिरण्यवाहवे सेनान्यै निशान्तभदयै नमो नमो वृक्षेभ्यो हरिः सेभ्यः वधौ नाम्बदयै नमो नमः सकृञ्जराय द्विगीमधि पदीनाम्बदयै नमो नमो हरिकेशाय भवेदिने गुट्टानाम्बदयै नमो नमो बबलुषाय व्याधिने नानाम्बदयै नमो नमो वंशहेत्यै जगदाम्बदयै नमो नमो
तदायिने केकाणम्बरयै नमो नमः लोदायाहं देवनानम्बरयै नमो नमो रोहिता रसपदये मृगाणम्बरयै नमो नमो भवन्तये पारिवस्विताय हुकवीडाम्बरयै नमो नमो भद्रिणे वाणिजाय गगाणम्बरयै नमो नमः चेतोगाय वृन्दयति पदीनाम्बरयै नमो नमः कृष्णाय दया धावते तद्वनाम्बरयै नमो नमः सहवानाय व्याधिन अव्याधिनीनाम्बरयै नमो नमो निगङ्गिणे रघुभाय सेनानाम्बरयै नमो नमो निजै रवि परिधराय